यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिर्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्नाश्लीलङ्गीर्तये देता एव देवता प्रीणाति पर्याप्यानन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहद्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति शतं जीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुः मरुतयेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्धाग्ने हविषोजुषानो घृतप्रतीको घृतयो निवेदि घृतं वीत्वा मधुचारुगव्यं विदेव पुत्रमभिरक्षतादिवं पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मिथुनैर्जायते यविदिशेदं विदिशोऽग्निहोत्रं जुह्वति यवचेनमेवं वेद शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यजमानस्य राजद्वारे राजमुखे सर्वदा दिग्विजयप्राप्तिरस्तु तथास्तु यजमानस्य उन्नत अधिकारयोग्यता सिद्धिरस्तु तथास्तु यजमानस्य मनस्संकल्पित कार्यदिग्विजयता मनोभीष्ट मनोवाञ्छा फलसिद्धिरस्तु तथास्तु यजमानस्य नूतन संवत्सरादिशुभ समये दिन प्रवर्तमानाभिवृद्धिरस्तु तथास्तु यजमानस्य नूतन व्यापारस्थलेषु स्थिरलक्ष्मी धान्यलक्ष्मी स्थैर्निवास सिद्धिरस्तु तथास्तु यजमानस्य कुमारस्य उन्नत उद्योग अधिकार योग्यता फलसिद्धिरस्तु तथास्तु शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति आयुरारोग्य पुत्रोग्राभिवृद्धिरस्तु समस्त सन्मङ्गलानि भवन्तु। మిగతా వాళ్ళు ఎవరైనా సన్మానం చేసేవాళ్ళు సత్కరించేవాళ్ళు అలాగే దేవుడి దగ్గర కొబ్బరికాయలు కొట్టేవాళ్ళు